महाकालेश्वराय नमः। नीलकण्ठेश्वराय नमः। रावणकृत श्री शिवताण्डव स्तोत्रद्वारा अर्चनम्। ॐ जटाटवीगलज्जल प्रवाहवावितस्थले गलेवलम्बलम्बितं भुजङ्गतुङ्गमालिकां डमट्टमट्टमट्टमन्निनादमट्टमर्मयं चकालचण्डताण्डवं तनोतु नः शिव। जटाकटाह सम्भ्रम भ्रमञ्जनं परिर्धरे विलोलवीचिवल्लरी विराजमानमूर्धने धगद्धगद्धगज्ज्वल नाटपट्टपावके किशोरचन्द्रशेखरे रतिप्रदक्षिणं धराधरेन्द्रनन्दने विलासबन्धुबन्धुना पुनर्दिगन्त सन्तति प्रमोदमान मानसे कृपाकटाक्ष धोरणे निरुद्धदुर्धरापदे क्वचिद्दिगम्बरे मनो विनोदमे सुवस्तुने जटाभुजङ्ग पिङ्गलत्पुरत्फणामणिप्रभाकदम्बकङ्कमध्यमाकलिप्तदिग्वधूमुखे उच्चरीयमेतुरे मनो विनोदमद्भुतं विभक्तभूतभर्तने सहस्रलोचन प्रभेदशेखरे प्रसूनधूनि धोरणे विधूतराङ्गिपीठभो भुजङ्गराजमालयानि बद्धजाटजूट। महाकालेश्वराय नमः। नीलकण्ठेश्वराय नमः। रावणकृत श्री शिवताण्डव स्तोत्र।